अग्निजरावे गृहेता घृतमस्यान्नं घृतप्रधस्त्वा सरिदो वहन्ते घृतं पिबन् स्वैजाक्षदेवान् घृतं विमक्षरे घृतमस्य योने घृते श्रितो घृतमुपस्य दाम अनुस्वदमावहाः मामयस्वस्वाकृतं वृषभवक्षिहव्यं समुद्वादोर्मिर्मरुभागम् उदारसुभागं सुनासममृतत्तमानुडो घृतस्य नाम मुख्यं जतस्तजिह्वा ध्यानस्तदे नमो नमः। ओम अग्निज्ञान महामन्त्रस्य నేను ఎలా చేస్తున్నాను దేవి స్వదాంతదాః భీమధ్వజం లోహితాక్షం సప్తాధ్యాదరస్తదే నమో నమః అగ్నిదేవో భవ ఓం అగ్నియే నమః ఓం ఆవగాయ నమః ఓం ఉదసేనాయ నమః ఓం సప్తజిహ్వాయ నమః ఓం దేవముఖాయ నమః ఓం అగ్నిపురుషాయ నమః ప్రబుర్యామి సత్యే నత్తా ప్రబుర్యామి సత్య ఉదోహమస్మి ఓం దేవస్య విధ ప్రసువామి ప్రజాపతిమావాహయామి పితామహావాహయామి पुष्पेण आसनं समर्पयामि ब्रह्मणे नमः पुष्पासनं समर्पयामि सोमाय नमः पुष्पासनं समर्पयामि ब्रह्मणे नमः आद्यं समर्पयामि सोमाय नमः अर्घ्यं समर्पयामि ब्रह्मणे नमः शुद्धोदक स्नानं समर्पयामि सोमाय नमः शुद्धोदक दण्डं शुद्धोदक स्नानं समर्पयामि ब्रह्मणे नमः गन्धं समर्पयामि सोमाय नमः श्रीचन्द्रं समर्पयामि ब्रह्मणे नमः पुष्पं समर्पयामि सोमाय नमः पुष्पं समर्पयामि ब्रह्म सोमाय नमः धूपमाग्रापयामि ओम ब्रह्मणे नमः सोमाय नमः धूपमाग्रापयामि प्रत्यक्षाः दीपं दर्शयामि विष्णुकर्माणि दीपं ब्रह्मणे नमः सोमाय नमः ओम बृहवोम चतुर्देक्षो धूपं दोपयामि विष्णुकर्माणि दीपं समर्पयामि सर्वोपचारां समर्पयामि टंकागुड नैवेद्यं समर्पयामि कदली बल काश्मीर बल सर्वनिवेदनं सोद बल निवेदनं समर्पयामि ब्रह्मणे नमः सोमाय नमः सर्वोपचारैरभ्यर्च्य ब्रह्मणे नमः सोमाय नमः नैवेद्यं निवेदनं समर्पयामि ओम ब्रह्मणे नमः सोमाय नमो नमः सर्वोपचारैरभ्यर्च्याः कर्पूर दिव्य नीराजनं समर्पयामि गोविन्दा ब्रह्मणे नमः सोमाय नमः सर्वोपचारां समर्पयामि।